श्री नरसिंहकवचम्। नरसिंहकवचं वक्ष्ये प्रह्लादेनोदितं पुरा। सर्वरक्षाकरं पुण्यं सर्वोपद्रवनाशनं सर्वसम्पत्करं चैव स्वर्गमोक्षप्रदायकं। ध्यात्वा नरसिंहं देवेशं हेमसिंहासनस्थितं विवृधास्यं त्रिनयनं शरदिन्दुसमप्रभं लक्ष्म्यालिङ्गितवामाङ्गं विभूतिपुरुपाश्रितं चतुर्भुजं कोमलाङ्गं स्वर्णकुण्डलशोभितं सरोजशोभितोरस्कं रत्नकेयूरमुद्रितं तप्तकाञ्चनसङ्काशं भीतनिर्मलवाससम् इन्द्रादिसुरमौलिस्थ स्फुरन्माणिक्यदीप्तिभिः विराजितपदद्वन्द्वं सङ्गचक्रादिहेदिभिः करुत्मदा सविनयं स्तूयमानं मुदान्वितं स्वहृत्कमलसंवासं कृत्वा दुःखवचं पठेत्। नृसिंहो मे शिरःपादु लोकरक्षात्मसंभव सर्वगोऽभिस्तम्भवास पालं मे रक्षतु त्वनिम्। नृसिंहो मे तृसौपादु सोमसूर्याग्निलोचन स्मृतिं मे पादु नृहरिर् मुनिवर्यस्तुतिप्रिय नासां मे सिंहनासस्तु मुखं लक्ष्मीमुखप्रिय सर्वविद्याधिपः नृसिंहो रसनां मम वक्त्रं पात्विन्दुवदन सदा प्रह्लादवन्दित नृसिंह पादु मे कण्ठं स्कन्दौ भूपरानन्दकृत् दिव्यास्त्रशोभितभुजो नृसिंह पादु मे भुजौ करौ मे देववरदो नृसिंह पादु सर्वतः हृदयं योगिसाध्यश्च निवासं पादु मे हरि मध्यं पादु हिरण्याक्ष वक्षकुक्षिविदारण नाभिं मे पादु नृहरि स्वनाभिब्रह्मसंस्तुत ब्रह्माण्डकोटयकट्यां यस्यासौ पादु मे कटिं गुह्यं मे पादु गुह्यानां मन्त्राणां गुह्यरूपदृक् ऊरु मनोभव पादु जानुनी नररूपदृक् जङ्घे पादु तराभहर्तायो असौ नृकेसरी सुरराज्यप्रदः पादौ मे नृहरीश्वर सहस्रशीर्षा पुरुषः पादु मे सर्वसस्तनुं महोग्रपूर्वदः पादु महावीराग्रजो अग्निद महाविष्णुर्दक्षिणेदु महाज्वालस्तु नैऋतौ पश्चिमे पादु सर्वेशो दिशि मे सर्वतोमुख नृसिंह पादु वायव्यां सौम्यां भूषणविग्रह ईशान्यां पादु भद्रो मे सर्वमङ्गलदायक संसारभयदः पादु मृत्योर्मृत्युर्नृकेशरी। इदं नरसिंहकवचं प्रह्लादमुखमण्डितं भक्तिमान्यः पठे नित्यं सर्वपापैः प्रमुच्यते पुत्रवान् लोके दीर्घायुरुपजायते यं यं कामयते कामं तं तं प्राप्नोत्यसंशयं सर्वत्र जयमाप्नोति सर्वत्र विजयी भवेत् भूम्यन्तरिक्षदिव्यानां ग्रहाणां विनिवारणं वृश्चिकोरकसम्भूतविषापहरणं परं ब्रह्मराक्षसयक्षाणां दूरोत्सारणकारणं पूर्जे वा तालपत्रे वा कवचं लिखितं शुभं करमूले धृतं येन सिद्ध्येयुः देवासुरमनुष्येषु स्वं स्वमेव जयं लभेत् एकसन्ध्यं त्रिसन्ध्यं वा यः पठेन्नियतो नरः सर्वमङ्गलमाङ्गल्यं भुक्तिं मुक्तिं स विन्दति 32 बडेच्युत्तात्मनां नृणां कवचस्यास्य मन्त्रस्य मन्त्रसिद्धिप्रजायते अनेन मन्त्रराजेन कृत्वा भस्माभिमन्त्रणं तिलकं विन्द्यसेत्यस्तु तस्य ग्रहभयं हरेत् त्रिवारं जपमानस्तु तत्तं वार्यभिमन्त्र्यस प्राशयेत्यो नरो मन्त्रं नृसिंहत्यानमाचरेत् तस्य रोगा प्रणश्यन्ति ये स्युकुक्षिसम्भवा किमत्र बहुनोक्तेन नृसिंहशत्रुसो भवेत् मनसा चिन्तितं यत् स तच्चाप्नोत्यसंशयं गर्जन्तं गर्जयन्तं निजभुजपटलं स्फोटयन्तं हठन्तं रूप्यन्तं तापयन्तं दिवि भुवि दितिजं क्षेपयन्तं क्षिपन्तं क्रन्दन्तं रोक्षयन्तं दिशि दिशि सततं संहरन्तं भरन्तं
వీక్షందం కూర్ణయందం సరనిగరసదైర్దివ్యసింహం నమామి. ఇది శ్రీ బ్రహ్మాండ పురాణే ప్రహ్లాదోక్తం శ్రీ నరసింహ కవచం సంపూర్ణం.